विष्णुं शशिवर्णं चतुर्भुजम् दुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नो वशान्दये शान्दागारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेकवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगि वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् ॐ विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभो भूतकृद्भूतभृग्भावो भुदा भूतात्मा भूतभावना भुदा भूदात्मा परमात्मा च मुक्तानां परमागति अव्ययपुरुषस्सा श्रीक्षेत्रज्ञोक्षर एव च योगो योगो विधां निधा प्रधानपुरुषेश्वर नारसिंहावो श्रीमान्केशव पुरुषोत्तमा सर्वशर्वशिवस्थाणोर्भुधा निर्निधिरव्यय सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वर स्वयं भुशम्भुरादित्य पुष्कराक्षो महास्वना अनादिनधनो धादाभिदा ददा ददा दुरुत्तमा अप्रमेयो हृषीकेश पद्मनाभो हमरप्रभो विश्वकर्मा मनुस्त्वश्वस्तविष्टस्तविरोध्रुव अग्राह्य शाश्वतकृष्णो लोहि दाक्षप्रचर्तना प्रभुदस्तृगकुब्धा मा पवित्रं मङ्गलं परम् प्राणो ज्येष्ठ श्रेष्ठ प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदन ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमा। अनुत्तमो दुरादर्श कृतज्ञरात्मवान् सुरेश शरणं शर्मा विश्वरेधा प्रजा भव व्याल प्रत्यय सर्वदर्शना अजः सर्वेश्वरसिद्धसिद्धिसर्वाधिरच्युता विषागभिरमेयात्मा सर्वयोगविनिश्रुता वसुर्वसुमना सत्या समात्मा समिल समा अमोघपुण्डरी कर्षविषकर्मा विषागुदी रुद्रो बिरा बभ्रुर्विषयो ली अमृतां शुद्भवो भानु शशविन्दु सुरेश्वर औषधं जगद सेदु सत्य धर्म पराक्रमा पवन पावनो नला

वासुदेवो राधिदेव अनुगुल सदा वर्त पद्मी पद्मनिभीक्षणा पद्मनाभोन्दाक्ष पद्मगर्भशरीर महाधिरधरो वृद्धान्मा महाक्षोगरुध्वज अधुर शरभो भीम समयज्ञो हविर्हरि सर्व लक्षण लक्षण्या लक्ष्मीवान समीचीन जय विक्षरो रोहिदो मार्गो हे दुर्दामोदर सः महीदरो महाभागो वेगवानमिदाक्षणा उद्भवक्षोभणो देव श्रीगर्भ परमेश्वरा कर्णं कारणं कर्ता विकर्ता गहनो गुह देवसायो व्यवस्थाना संस्थानस्थानदुद्रवा परदीप परमस्पष्ट सुष्ट पुष्ट शुभेष्णा रामो विरामो विरदो मार्गो नेयो नया वीरशक्तिमलां श्रेष्ठो धर्मो धर्मविदुत्तमा वैगुण्डः पुरुष

सर्वदर्शी मुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रत सुमुखसूक्ष्म सुघोष सुव्रद सुह मनोहरो जिदक्रोधो स्वाबन स्ववशो व्यापीनैकात्मा वत्सरो वत्सरो वत्सी रीक्षरम् अभिज्ञादा सहस्रां शुर्विधा कृत लक्षणा गभस्ति नेमि सत्वस्तसिंहो भूतमहेश्वर आदिदेवो महादेवो देवेशो देव उत्तरो गो दुर्गोप्ता ज्ञानगम्य पुरादना शरीर कवीन्द्रो भूरि दक्षणा सोमवो अमृतम्पति साक्षि मुगुन्दो अमित विक्रमा अम्भो निधिरनन्दात्मा महोदयो अजो महार्ह स्वभाव्योजिता मित्र प्रमोदना आनन्दो नन्दनो नन्द सत्य धर्म त्रिविक्रमा महर्षि कपिलाचार्य कृतज्ञो त्रिपुतस्त्रिदिशाध्यक्षो महाशृङ्गकृदान्धकृ महावराहो गोविन्द सुषेण कनगाङ्गधी गुह्यो गभीरोघनो गुप्तचक्र गदाधरा वेद स्वोजित कृष्णो दृढसङ्घर्षणोच वरुणो वारुणो वृक्ष पुष्कराक्षो महामना भगवान् बगहानन्दी वनमाली हलायुधा आदित्यो ज्योतिरादित्य सहिष्णुर्गति सत्तमा സുധന ഗണ്ഡ പരശൂർ ദുണോ ദ്രവിണ പ്രദൃക്സർവൃവ്യസോ വാചസ് പതിരോ നിജ ത്രമഗ സാമുവാണേഷ ജം സൃമോ നിഷ്ടീ പരാണ शुभांग शांध कुया गोहिदुर्गोप्ता गो वृषभाक्षरतीवृत मेत क्षेम कृचिवा श्रीवत्स वक्ष श्रीवास श्रीपति श्रीमता श्रीध श्रीनिवास श्रीनिधि श्री विभाव श्रीधर श्रेया श्रेय श्रेया

एगोलैकसवक्किन्यत्तत्पदमनुत्तमं लोगबन्धुर्लोकनादो माधवो भक्तवल्सला सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनङ्गदी वीरहाविषमः शून्यो कृताशीलजलश्चला अमानीमानदो मान्यो लोगस्वामी लोक संमेधामेधजो धन्या सत्यमेधा दराधरा

ಮನ್ನ ಆತ್ಮ ಯೋನಿ ಸ್ವಯಂ ಜಾತೋ ಬೈಖಾನ ದೇವೀ ನಂದನ ಸೃಷ್ಟ ಕ್ಷಿರೀಶ ಪಾಪನಾಶನ ಶಂಗ ಪ್ರಗೀ ಚ ಕ್ಲೀಶಾಂಗ ದನ್ವಾಧರ ರಾಕ್ಷೋಭ್ಯ ಸರ್ವರ

ಆನ್ಮಯೋ ಸ್ವಯಂ ಜಾದೋ ವೈಗಾನ ಸಾಮಗಾಯನ ದೇವಗಿ ನಂದನ ಶಪ್ಪಾಬನಾಶನ ಶಂಗ ಶಂ ಚಕ್ರಿ ಚಕ್ರೀ ಶಂಗ ರದಾಂಗ ಪಾಣಿ ರಕ್ಷೋಭ್ಯ ಸರ್ವ ಪ್ರಹಾಯಿ ಸರ್ವ್ರಹಣಾ വനമാലി ഗതീ ശി ശീ ചക്ന്ദഗി ശ്രീമന്നാരായണോ വിഷ്ണുർ വാസുദേവോ അഭിരക്ഷതു വനമാലി ഗതീ ശി ശംഗീ ചക്രീച്ചു നന്ദഗി ശ്രീമന്നാരായണോ വിഷ്ണുർ വാസുദേവോ അഭിരക്ഷതു വനമാലി ഗതീ ശി സംഗീ ചക്രീച്ചു നന്ദഗി ശ്രീമന്നാരായണോ വിഷ്ണുർ വാസുദേവോ അഭിരക്ഷതു